ओम श्री गणेशाय नमः। अथ श्री गणेशमानस पूजा स्तोत्र। वात्सल्य भाजन मगाधिप कन्यकाया मात्सर्य शून्य हृदयैर्भुवि भावनीयम्। प्रत्योह जात विनिपातन लब्धवर्ण मत्योर्जितं हृदि भजामि गणाधिनाथम्। आवाहयामि गणनाथमुमामहेश सर्वस्वभूतमपनीतदुरन्तरायम्। योगीन्द्रमानससरोरुहंस विकास लीलाविशेषचतुरं निगमान्तनिष्ठम्। माणिक्यमञ्जुलमरीचिमनोज्ञपार्श्वम् सान्द्रीभवन्मरकतावलिमेचकाभम्। मुक्तामणिप्रकरमे दुरितान्तरालम् रत्नासनं तव हृदा परिकल्पयामि। गंगादिपुण्यसरितां परिपूततीर्थे पाद्यं तवाद्यवधिशून्य समर्पयामि। अर्घ्यं ददाम्यहमनर्घगुणाभिराम प्रत्योहवारण सुवारणवक्त्रतुभ्यं। प्रत्याहृतैरखिलपुण्यसरिद्वराभ्यं तीर्थैर्ददाम्यमलमाचमनं च तुभ्यं। सूक्तादिमन्त्रनिवहैरभिमन्त्रितैश्च पुण्योदकैस्तव शिरः स्नपयाम्यजस्रम्। आचूडमाचरमणम्यभिषिच्य तीर्थैः आलोक्यन्नखिलमङ्गलमाननं ते। आनन्दनिर्भरमनाश्चुलुकीकृताक्षः किं वा भवामि सकलीकृतपुण्यजनमा। कस्तूरिका घुमघुमीकृतचन्दनानि दिव्यं दुकूलयुगलं च ददामि तुभ्यं। यज्ञोपवीतमभिमन्त्रितमर्पयामि दिव्यांश्च भूषणगणान् प्रतिपादयामि। जातिसुचम्पकसरोरुहकुन्दमल्ली बिल्वादिभिर्बहुविधैरितरैश्च पुष्पैः त्वामर्चयन्नमरसंहितसेव्यमानम्। आराध्वजामि तु कदा कृतकृत्यभावम्। स्वामिन् ददाम्यगरुगुग्गुलचन्दनादि धूपान् सुगन्धभरितान् शिवसूनवेते। आजप्लुतामलसुवर्तिभिरेधमाना मादर्शयामि ननु ते तपनीयदीपम्। चोष्यैश्च भक्ष्यनिवहैश्च करम्बितं ते भोज्यं ददामि गणनायक दिव्यमन्त्रम्। आमोदकं च गिरिजासुतमोदकानां स्वामिन् परश्यतमपि प्रतिपादयामि। आनम्रनाक्यगणमञ्जुलमौलिमाला नीराज्यमानचरणद्वयविघ्नहन्तः कर्पूरदीपनिवहैस्तव पादपद्मम्। नीराजयामि ननु मां परिपाहि भक्तम्। पुष्पाञ्जलिं प्रचुरयामि सुवर्णपुष्पैः सनमन्त्रपुष्पमपि च प्रतिपादयामि। सर्वोपचारपनिवहाश्च समर्पयामि। स्वामिन् गणाधिपसमुद्धर मां भवाब्धेः। नारोग्यमद्य कलयेन च भोग्यजातं भाग्यं न वा विषयलं पटतानि दानम्। वैराग्यमेव सुतरामुपलम्भयन् मां
स्वामिन् समुद्धर भवाम्बुनिधेर्दुरन्तात् इत्थं गणाधिपतिमानसपूजनं यः कैवल्यदं सुललितं पठतीह भक्त्या नागामि जन्म भयमस्ति हि तस्य पुंसः कैवल्यसौधमचिरादनुवीक्ष्यते सः वात्सल्यभाजनमगाधिपकन्यकाया मात्सर्यशून्यहृदयैर्भुवि भावनीयम् प्रत्योहजातविनिपातनलब्धवर्णा मत्योर्जितं हृदि भजामि गणाधिनाथम् आवाहयामि गणनाथमुमामहेश सर्वस्वभूतमपनीतदुरन्तरायम् योगीन्द्रमानससरोरुहंस विकास लीलाविशेषचतुरं निगमान्तनिष्ठम् माणिक्यमञ्जुलमरीचिमनोज्ञपार्श्वम् सान्द्रीभवन्मरकतावलिमेचकाभम् मुक्तामणिप्रकरमे दुरितान्तरालम् रत्नासनं तव हृदा परिकल्पयामि गंगादिपुण्यसरितां परिपूततीर्थे पाद्यं तवाद्यवधिशून्य समर्पयामि अर्घ्यं ददाम्यहमनर्घगुणाभिराम प्रत्योहवारणसुवारणवक्त्रतुभ्यम् प्रत्याहृतैरखिलपुण्यसरिद्वराभ्यां तीर्थैर्ददाम्यमलमाचमनं च तुभ्यं सूक्तादिमन्त्रनिवहैरभिमन्त्रितैश्च पुण्योदकैस्तव शिरः स्नपयाम्यजस्रम् आचूडमाचरमणम्यभिषिच्य तीर्थैः आलोक्यन्नखिलमङ्गलमाननं ते आनन्दनिर्भरमनाश्चुलुकीकृताक्षः किं वा भवामि सकलीकृतपुण्यजनमा कस्तूरिका घुमघुमीकृतचन्दनानि दिव्यं दुकूलयुगलं च ददामि तुभ्यम् यज्ञोपवीतमभिमन्त्रितमर्पयामि दिव्यांश्च भूषणगणान् प्रतिपादयामि जातिसुचम्पकसरोरुहकुन्दमल्ली बिल्वादिभिर्बहुविधैरितरैश्च पुष्पैः त्वामरचयन्नमरसंहितसेव्यमानम् आराध्वजामि तु कदा कृतकृत्यभावम् स्वामिन् ददाम्यगरुगुग्गुलचन्दनादि धूपान् सुगन्धभरितान् शिवसूनवेते आजप्लुतामलसुवर्तिभिरेधमाना मा दर्शयामि ननु ते तपनीयदीपम् चोष्यैश्च भक्ष्यनिवहैश्च करम्बितं ते भोज्यं ददामि गणनायक दिव्यमन्त्रम् आमोदकं च गिरिजासुतमोदकानां स्वामिन् परश्यतमपि प्रतिपादयामि आनम्रनाक्यगणमञ्जुलमौलिमाला नीराज्यमानचरणद्वयविघ्नहन्तः कर्पूरदीपनिवहैस्तव पादपद्मम् नीराजयामि ननु मां परिपाहि भक्तम् पुष्पाञ्जलिं प्रचुरयामि सुवर्णपुष्पैः सनमन्त्रपुष्पमपि च प्रतिपादयामि सर्वोपचारपनिवहाश्च समर्पयामि
स्वामिन् गणाधिपसमुद्धर मां भवाब्धेः नारोग्यमद्य कलये न च भोग्यजातं भाग्यं न वा विषयलं पटता निदानं वैराग्यमेव सुतरामुपलम्भयन् मां स्वामिन् समुद्धर भवाम्बुनिधेर्दुरन्तात् इत्थं गणाधिपतिमानसपूजनं यः कैवल्यदं सुललितं पठतीह भक्त्या नागामि जन्म भयमस्ति हि तस्य पुंसः कैवल्यसौधमचिरादनुवीक्ष्यते सः वात्सल्यभाजनमगाधिपकन्यकाया मात्सर्यशून्यहृदयैर्भुवि भावनीयम् प्रत्योहजातविनिपातनलब्धवर्णा मत्योर्जितं हृदि भजामि गणाधिनाथम् आवाहयामि गणनाथमुमामहेश सर्वस्वभूतमपनीतदुरन्तरायम् योगीन्द्रमानससरोरुहंस विकास लीलाविशेषचतुरं निगमान्तनिष्ठं माणिक्यमञ्जुलमरीचिमनोज्ञपार्श्वं सान्द्रीभवन्मरकतावलिमेचकाभं मुक्तामणिप्रकरमे दुरितान्तरालम् रत्नासनं तव हृदा परिकल्पयामि गंगादिपुण्यसरितां परिपूततीर्थैः पाद्यं तवाद्यवधिशून्य समर्पयामि अर्घ्यं ददाम्यहमनर्घगुणाभिराम प्रत्योहवारणसुवारणवक्त्रतुभ्यं प्रत्याहृतैरखिलपुण्यसरिद्वराभ्यां तीर्थैर्ददाम्यमलमाचमनं च तुभ्यं सूक्तादिमन्त्रनिवहैरभिमन्त्रितैश्च पुण्योदकैस्तव शिरः स्नपयाम्यजस्रम् आचूडमाचरमणम्यभिषिच्य तीर्थैः आलोक्यन्नखिलमङ्गलमाननं ते आनन्दनिर्भरमनाश्चुलुकीकृताक्षः किं वा भवामि सकलीकृतपुण्यजनमा कस्तूरिका घुमघुमीकृतचन्दनानि दिव्यं दुकूलयुगलं च ददामि तुभ्यम् यज्ञोपवीतमभिमन्त्रितमर्पयामि दिव्यांश्च भूषणगणान् प्रतिपादयामि जातिसुचम्पकसरोरुहकुन्दमल्ली बिल्वादिभिर्बहुविधैरितरैश्च पुष्पैः त्वामरचयन्नमरसंहितसेव्यमानम् आराध्वजामि तु कदा कृतकृत्यभावम् स्वामिन् ददाम्यगरुगुग्गुलचन्दनादि धूपान् सुगन्धभरितान् शिवसूनवेते आजप्लुतामलसुवर्तिभिरेधमाना मा दर्शयामि ननु ते तपनीयदीपम् चोष्यैश्च भक्ष्यनिवहैश्च करम्बितं ते भोज्यं ददामि गणनायक दिव्यमन्त्रम् आमोदकं च गिरिजासुतमोदकानां स्वामिन् परशतमपि प्रतिपादयामि आनम्रनाक्यगणमञ्जुलमौलिमाला नीराज्यमानचरणद्वयविघ्नहन्तः कर्पूरदीपनिवहैस्तव पादपद्मम् नीराजयामि ननु मां परिपाहि भक्तम्
पुष्पाञ्जलिं प्रचुरयामि सुवर्णपुष्पैः सन्मन्त्रपुष्पमपि च प्रतिपादयामि सर्वोपचारपनिवहाश्च समर्पयामि स्वामिन् गणाधिपसमुद्धर मां भवाब्धेः नारोग्यमद्य कलये न च भोग्यजातं भाग्यं न वा विषयलं पटता निदानं वैराग्यमेव सुतरामुपलम्भयन् मां स्वामिन् समुद्धर भवाम्बुनिधेर्दुरन्तात् इत्थं गणाधिपतिमानसपूजनं यः कैवल्यदं सुललितं पठतीह भक्त्या नागामि जन्म भयमस्ति हि तस्य पुंसः कैवल्यसौधमचिरादनुवीक्ष्यते सः वात्सल्यभाजनमगाधिपकन्यकाया मात्सर्यशून्यहृदयैर्भुवि भावनीयं प्रत्योहजातविनिपातनलब्धवर्णा मत्योर्जितं हृदि भजामि गणाधिनाथम् आवाहयामि गणनाथमुमामहेश सर्वस्वभूतमपनीतदुरन्तरायम् योगीन्द्रमानससरोरुहंस लीलाविशेषचतुरं निगमान्तनिष्ठम् माणिक्यमञ्जुलमरीचिमनोज्ञपार्श्वं सान्द्रीभवन्मरकतावलिमेचकाभं मुक्तामणिप्रकरमे दुरितान्तरालम् रत्नासनं तव हृदा परिकल्पयामि गङ्गादिपुण्यसरितां परिपूततीर्थैः पाद्यं तवाद्यवधिशून्यसमर्पयामि अर्घ्यं ददाम्यहमनर्घगुणाभिराम प्रत्योहवारणसुवारणवक्त्रतुभ्यं प्रत्याहृतैरखिलपुण्यसरिद्वराभ्यां तीर्थैर्ददाम्यमलमाचमनं च तुभ्यं सूक्तादिमन्त्रनिवहैरभिमन्त्रितैश्च पुण्योदकैस्तव शिरः स्नपयाम्यजस्रम् आचूडमाचरमणम्यभिषिच्य तीर्थैः आलोक्यन्नखिलमङ्गलमाननं ते आनन्दनिर्भरमनाश्चुलुकीकृताक्षः किं वा भवामि सकलीकृतपुण्यजनमा कस्तूरिका घुमघुमीकृतचन्दनानि दिव्यं दुकूलयुगलं च ददामि तुभ्यम् यज्ञोपवीतमभिमन्त्रितमर्पयामि दिव्यांश्च भूषणगणान् प्रतिपादयामि जातिसुचम्पकसरोरुहकुन्दमल्ली बिल्वादिभिर्बहुविधैरितरैश्च पुष्पैः त्वामरचयन्नमरसंहितसेव्यमानम् आराध्वजामि तु कदा कृतकृत्यभावम् स्वामिन् ददाम्यगरुगुग्गुलचन्दनादि धूपान् सुगन्धभरितान् शिवसूनवेते आजप्लुतामलसुवर्तिभिरेधमाना मा दर्शयामि ननु ते तपनीयदीपं चोष्यैश्च भक्ष्यनिवहैश्च करम्बितं ते भोज्यं ददामि गणनायक दिव्यमन्त्रम् आमोदकं च गिरिजासुतमोदकानां स्वामिन् परशतमपि प्रतिपादयामि आनम्रनाक्यगणमञ्जुलमौलिमाला
नीराज्यमानचरणद्वयविघ्नहन्तः कर्पूरदीपनिवहैस्तव पादपद्मम् नीराजयामि ननु मां परिपाहि भक्तम् पुष्पाञ्जलिं प्रचुरयामि सुवर्णपुष्पैः सन्मन्त्रपुष्पमपि च प्रतिपादयामि सर्वोपचारपनिवहाश्च समर्पयामि स्वामिन् गणाधिपसमुद्धर मां भवाब्धेः नारोग्यमद्य कलये न च भोग्यजातम् भाग्यं न वा विषयलं पटता निदानं वैराग्यमेव सुतरामुपलम्भयन् मां स्वामिन् समुद्धर भवाम्बुनिधेर्दुरन्तात् इत्थं गणाधिपतिमानसपूजनं यः कैवल्यदं सुललितं पठतेह भक्त्या नागामि जन्म भयमस्ति हि तस्य पुंसः कैवल्यसौधमचिरादनुवीक्ष्यते सः वात्सल्यभाजनमगाधिपकन्यकाया मात्सर्यशून्यहृदयैर्भुवि भावनीयम् प्रत्योहजातविनिपातनलब्धवर्णा मत्योर्जितं हृदि भजामि गणाधिनाथम् आवाहयामि गणनाथमुमामहेश सर्वस्वभूतमपनीतदुरन्तरायम् योगीन्द्रमानससरोरुहंस लीलाविशेषचतुरं निगमान्तनिष्ठम् माणिक्यमञ्जुलमरीचिमनोज्ञपार्श्वम् सान्द्रीभवन्मरकतावलिमेचकाभम् मुक्तामणिप्रकरमे दुरितान्तरालम् रत्नासनं तव हृदा परिकल्पयामि गङ्गादिपुण्यसरितां परिपूततीर्थैः पाद्यं तवाद्यवधिशून्यसमर्पयामि अर्घ्यं ददाम्यहमनर्घगुणाभिराम प्रत्योहवारणसुवारणवक्त्रतुभ्यं प्रत्याहृतैरखिलपुण्यसरिद्वराभ्यां तीर्थैर्ददाम्यमलमाचमनं च तुभ्यं सूक्तादिमन्त्रनिवहैरभिमन्त्रितैश्च पुण्योदकैस्तव शिरः स्नपयाम्यजस्रम् आचूडमाचरमणम्यभिषिच्य तीर्थैः आलोक्यन्नखिलमङ्गलमाननं ते आनन्दनिर्भरमनाश्चुलुकीकृताक्षः किं वा भवामि सकलीकृतपुण्यजनमा कस्तूरिका घुमघुमीकृतचन्दनानि दिव्यं दुकूलयुगलं च ददामि तुभ्यम् यज्ञोपवीतमभिमन्त्रितमर्पयामि दिव्यांश्च भूषणगणान् प्रतिपादयामि जातिसुचम्पकसरोरुहकुन्दमल्ली बिल्वादिभिर्बहुविधैरितरैश्च पुष्पैः त्वामरचयन्नमरसंहितसेव्यमानम् आराध्वजामि तु कदा कृतकृत्यभावम् स्वामिन् ददाम्यगरुगुग्गुलचन्दनादि धूपान् सुगन्धभरितान् शिवसूनवेते आजप्लुतामलसुवर्तिभिरेधमाना मा दर्शयामि ननु ते तपनीयदीपम् चोष्यैश्च भक्ष्यनिवहैश्च करम्बितं ते भोज्यं ददामि गणनायक दिव्यमन्त्रम्
आमोदकं च गिरिजासुतमोदकानां स्वामिन् परश्यतमपि प्रतिपादयामि। आनम्रनाक्यगणमञ्जुलमौलिमाला नीराज्यमानचरणद्वयविघ्नहन्तः कर्पूरदीपनिवहैस्तव पादपद्मं नीराजयामि ननु मां परिपाहि भक्तं। पुष्पाञ्जलिं प्रचुरयामि सुवर्णपुष्पैः सन्मन्त्रपुष्पमपि च प्रतिपादयामि। सर्वोपचारपनिवहाश्च समर्पयामि। स्वामिन् गणाधिपसमुद्धर मां भवाब्धेः। नारोग्यमद्य कलये न च भोग्यजातं भाग्यं न वा विषयलं पटता निदानं। वैराग्यमेव सुतरामुपलम्भयन् मां स्वामिन् समुद्धर भवाम्बुनिधेर्दुरन्तात्। इत्थं गणाधिपतिमानसपूजनं यः कैवल्यदं सुललितं पठतेह भक्त्या नागामि जन्म भयमस्ति हि तस्य पुंसः। कैवल्यसौधमचिरादनुवीक्ष्यते सः। वात्सल्यभाजनमगाधिपकन्यकाया मात्सर्यशून्यहृदयैर्भुवि भावनीयं। प्रत्योहजातविनिपातनलब्धवर्णा मत्योर्जितं हृदि भजामि गणाधिनाथम्। आवाहयामि गणनाथमुमामहेश सर्वस्वभूतमपनीतदुरन्तरायम्। योगीन्द्रमानससरोरुहंस लीलाविशेषचतुरं निगमान्तनिष्ठम्। माणिक्यमञ्जुलमरीचिमनोज्ञपार्श्वं सान्द्रीभवन्मरकतावलिमेचकाभं। मुक्तामणिप्रकरमे दुरितान्तरालम् रत्नासनं तव हृदा परिकल्पयामि। गङ्गादिपुण्यसरितां परिपूततीर्थैः पाद्यं तवाद्यवधिशून्य समर्पयामि। अर्घ्यं ददाम्यहमनर्घगुणाभिराम प्रत्योहवारणसुवारणवक्त्रतुभ्यं। प्रत्याहृतैरखिलपुण्यसरिद्वराभ्यां तीर्थैर्ददाम्यमलमाचमनं च तुभ्यं। सूक्तादिमन्त्रनिवहैरभिमन्त्रितैश्च पुण्योदकैस्तव शिरः स्नपयाम्यजस्रम्। आचूडमाचरमणम्यभिषिच्य तीर्थैः आलोक्यन्नखिलमङ्गलमाननं ते। आनन्दनिर्भरमनाश्चुलुकीकृताक्षः किं वा भवामि सकलीकृतपुण्यजनमा। कस्तूरिका घुमघुमीकृतचन्दनानि दिव्यं दुकूलयुगलं च ददामि तुभ्यम्। यज्ञोपवीतमभिमन्त्रितमर्पयामि। दिव्यांश्च भूषणगणान् प्रतिपादयामि। जातिसुचम्पकसरोरुहकुन्दमल्ली बिल्वादिभिर्बहुविधैरितरैश्च पुष्पैः त्वामरचयन्नमरसंहितसेव्यमानम्। आराध्वजामि तु कदा कृतकृत्यभावम्। स्वामिन् ददाम्यगरुगुग्गुलचन्दनादि धूपान् सुगन्धभरितान् शिवसूनवेते। आजप्लुतामलसुवर्तिभिरेधमाना
मादर्शयामि ननु ते तपनीयदीपं चोष्यैश्च भक्ष्यनिवहैश्च करं वितं ते भोज्यं ददामि गणनायकदिव्यमन्त्रम् आमोदकं च गिरिजासुतमोदकानां स्वामिन् परश्यतमपि प्रतिपादयामि आनम्रनाक्यगणमञ्जुलमौलिमाला नीराज्यमानचरणद्वयविघ्नहन्तः कर्पूरदीपनिवहैस्तव पादपद्मं नीराजयामि ननु मां परिपाहि भक्तं पुष्पाञ्जलिं प्रचुरयामि सुवर्णपुष्पैः सन्मन्त्रपुष्पमपि च प्रतिपादयामि सर्वोपचारपनिवहाश्च समर्पयामि स्वामिन् गणाधिपसमुद्धर मां भवाब्धेः नारोग्यमद्य कलयेन च भोग्यजातं भाग्यं न वा विषयलं पटता निदानं वैराग्यमेव सुतरामुपलम्भयन् मां स्वामिन् समुद्धर भवाम्बुनिधेर्दुरन्तात् इत्थं गणाधिपतिमानसपूजनं यः कैवल्यदं सुललितं पठतीह भक्त्या नागामि जन्म भयमस्ति हि तस्य पुंसः कैवल्यसौधमचिरादनुवीक्ष्यते सः वात्सल्यभाजनमगाधिपकन्यकाया मात्सर्यशून्यहृदयैर्भुवि भावनीयं प्रत्योहजातविनिपातनलब्धवर्णा मत्योर्जितं हृदि भजामि गणाधिनाथम् आवाहयामि गणनाथमुमामहेश सर्वस्वभूतमपनीतदुरन्तरायम् योगीन्द्रमानससरोरुहंस विकास लीलाविशेषचतुरं निगमान्तनिष्ठं माणिक्यमञ्जुलमरीचिमनोज्ञपार्श्वं सान्द्रीभवन्मरकतावलिमेचकाभं मुक्तामणिप्रकरमे दुरितान्तरालम् रत्नासनं तव हृदा परिकल्पयामि गङ्गादिपुण्यसरितां परिपूततीर्थैः पाद्यं तवाद्यवधिशून्य समर्पयामि अर्घ्यं ददाम्यहमनर्घगुणाभिराम प्रत्योहवारणसुवारणवक्त्रतुभ्यं प्रत्याहृतैरखिलपुण्यसरिद्वराभ्यां तीर्थैर्ददाम्यमलमाचमनं च तुभ्यं सूक्तादिमन्त्रनिवहैरभिमन्त्रितैश्च पुण्योदकैस्तव शिरः स्नपयाम्यजस्रम् आचूडमाचरमणम्यभिषिच्य तीर्थैः आलोक्यन्नखिलमङ्गलमाननं ते आनन्दनिर्भरमनाश्चुलुकीकृताक्षः किं वा भवामि सकलीकृतपुण्यजनमा कस्तूरिका घुमघुमीकृतचन्दनानि दिव्यं दुकूलयुगलं च ददामि तुभ्यं यज्ञोपवीतमभिमन्त्रितमर्पयामि दिव्यांश्च भूषणगणान् प्रतिपादयामि जातिसुचम्पकसरोरुहकुन्दमल्ली बिल्वादिभिर्बहुविधैरितरैश्च पुष्पैः त्वामर्चयन्नमरसंहितसेव्यमानम्
आराध्वजामि तु कदा कृतकृत्यभावं स्वामिन् ददाम्यगरुगुग्गुलचन्दनादि धूपान् सुगन्धभरितान् शिवसूनवेते आजप्लुतामलसुवर्तिभिरेधमाना मा दर्शयामि ननु ते तपनीयदीपं चोष्यैश्च भक्ष्यनिवहैश्च करम्बितं ते भोज्यं ददामि गणनायकदिव्यमन्त्रम् आमोदकं च गिरिजासुतमोदकानां स्वामिन् परश्यतमपि प्रतिपादयामि आनम्रनाक्यगणमञ्जुलमौलिमाला नीराज्यमानचरणद्वयविघ्नहन्तः कर्पूरदीपनिवहैस्तव पादपद्मं नीराजयामि ननु मां परिपाहि भक्तं पुष्पाञ्जलिं प्रचुरयामि सुवर्णपुष्पैः सन्मन्त्रपुष्पमपि च प्रतिपादयामि सर्वोपचारपनिवहाश्च समर्पयामि स्वामिन् गणाधिपसमुद्धर मां भवाब्धेः नारोग्यमद्य कलयेन च भोग्यजातं भाग्यं न वा विषयलं पटता वैराग्यमेव सुतरामुपलम्भयन्मां स्वामिन् समुद्धर भवाम्बुनिधेर्दुरन्तात् इत्थं गणाधिपतिमानसपूजनं यः कैवल्यदं सुललितं पठतीह भक्त्या नागामि जन्म भयमस्ति हि तस्य पुंसः कैवल्यसौधमचिरादनुवीक्ष्यते सः वात्सल्यभाजनमगाधिपकन्यकाया मात्सर्यशून्यहृदयैर्भुवि भावनीयम् प्रत्योहजातविनिपातनलब्धवर्णा मत्योर्जितं हृदि भजामि गणाधिनाथम् आवाहयामि गणनाथमुमामहेश सर्वस्वभूतमपनीतदुरन्तरायम् योगीन्द्रमानससरोरुहंसविकास लीलाविशेषचतुरं निगमान्तनिष्ठम् माणिक्यमञ्जुलमरीचिमनोज्ञपार्श्वम् सान्द्रीभवन्मरकतावलिमेचकाभं मुक्तामणिप्रकरमे दुरितान्तरालं रत्नासनं तव हृदा परिकल्पयामि गङ्गादिपुण्यसरितां परिपूततीर्थैः पाद्यं तवाद्यवधिशून्यसमर्पयामि अर्घ्यं ददाम्यहमनर्घगुणाभिराम प्रत्योहवारणसुवारणवक्त्रतुभ्यं प्रत्याहृतैरखिलपुण्यसरिद्वराभ्यं तीर्थैर्ददाम्यमलमाचमनं च तुभ्यं सूक्तादिमन्त्रनिवहैरभिमन्त्रितैश्च पुण्योदकैस्तव शिरः स्नपयाम्यजस्रम् आचूडमाचरमणम्यभिषिच्य तीर्थैः आलोक्यन्नखिलमङ्गलमाननं ते आनन्दनिर्भरमनाश्चुलुकीकृताक्षः किं वा भवामि सकलीकृतपुण्यजनमा कस्तूरिका घुमघुमीकृतचन्दनानि दिव्यं दुकूलयुगलं च ददामि तुभ्यं यज्ञोपवीतमभिमन्त्रितमर्पयामि दिव्यांश्च भूषणगणान् प्रतिपादयामि
जाति सुचंपक सरोरुह कुंदमल्ली बिल्वादिभिर्बहुविधैरितरैश्च पुष्पैः त्वामर्चयन्नमर संहित सेव्यमानम् आराध्वजामि तु कदा कृतकृत्य भावम् स्वामिन् ददाम्यगरुगुग्गुलचन्दनादि धूपान् सुगन्धभरितान् शिवसूनवेते आजप्लुतामलसुवर्तिभिरेधमाना मा दर्शयामि ननु ते तपनीयदीपम् चोष्यैश्च भक्ष्यनिवहैश्च करम्बितं ते भोज्यं ददामि गणनायक दिव्यमन्त्रम् आमोदकं च गिरिजासुतमोदकानां स्वामिन् परश्यतमपि प्रतिपादयामि आनम्रनाक्यगणमञ्जुलमौलिमाला नीराज्यमानचरणद्वयविघ्नहन्तः कर्पूरदीपनिवहैस्तव पादपद्मम् नीराजयामि ननु मां परिपाहि भक्तम् पुष्पाञ्जलिं प्रचुरयामि सुवर्णपुष्पैः सनमन्त्रपुष्पमपि च प्रतिपादयामि सर्वोपचारपनिवहाश्च समर्पयामि स्वामिन् गणाधिपसमुद्धर मां भवाब्धेः नारोग्यमद्य कलयेन च भोग्यजातम् भाग्यं न वा विषयलं पटता निदानम् वैराग्यमेव सुतरामुपलम्भयन्मां स्वामिन् समुद्धर भवाम्बुनिधेर्दुरन्तात् इत्थं गणाधिपतिमानसपूजनं यः कैवल्यदं सुललितं पठतीह भक्त्या नागामि जन्म भयमस्ति हि तस्य पुंसः कैवल्यसौधमचिरादनुवीक्ष्यते सः वात्सल्यभाजनमगाधिपकन्यकाया मात्सर्यशून्यहृदयैर्भुवि भावनीयम् प्रत्योहजातविनिपातनलब्धवर्णा मत्योर्जितं हृदि भजामि गणाधिनाथम् आवाहयामि गणनाथमुमामहेश सर्वस्वभूतमपनीतदुरन्तरायम् योगीन्द्रमानससरोरुहंस विकास लीलाविशेषचतुरं निगमान्तनिष्ठम् माणिक्यमञ्जुलमरीचिमनोज्ञपार्श्वम् सान्द्रीभवन्मरकतावलिमेचकाभम् मुक्तामणिप्रकरमे दुरितान्तरालम् रत्नासनं तव हृदा परिकल्पयामि गङ्गादिपुण्यसरितां परिपूततीर्थैः पाद्यं तवाद्यवधिशून्य समर्पयामि अर्घ्यं ददाम्यहमनर्घगुणाभिराम प्रत्योहवारणसुवारणवक्त्रतुभ्यं प्रत्याहृतैरखिलपुण्यसरिद्वराभ्यं तीर्थैर्ददाम्यमलमाचमनं च तुभ्यं सूक्तादिमन्त्रनिवहैरभिमन्त्रितैश्च पुण्योदकैस्तव शिरः स्नपयाम्यजस्रम् आचूडमाचरमणम्यभिषिच्य तीर्थैः आलोक्यन्नखिलमङ्गलमाननं ते आनन्दनिर्भरमनाश्चुलुकीकृताक्षः किं वा भवामि सकलीकृतपुण्यजनमा कस्तूरिका घुमघुमीकृतचन्दनानि
दिव्यं दुकूलयुगलं च ददामि तुभ्यं यज्ञोपवीतमभिमन्त्रितमर्पयामि दिव्यांश्च भूषणगणान् प्रतिपादयामि जातिसुचम्पकसरोरुहकुन्दमल्ली बिल्वादिभिर्बहुविधैरितरैश्च पुष्पैः त्वामर्चयन्नमरसंहितसेव्यमानम् आराध्वजामि तु कदा कृतकृत्यभावम् स्वामिन् ददाम्यगरुगुग्गुलचन्दनादि धूपान् सुगन्धभरितान् शिवसूनवेते आजप्लुतामलसुवर्तिभिरेधमाना मादर्शयामि ननु ते तपनीयदीपं चोष्यैश्च भक्ष्यनिवहैश्च करम्बितं ते भोज्यं ददामि गणनायकदिव्यमन्त्रम् आमोदकं च गिरिजासुतमोदकानां स्वामिन् परश्यतमपि प्रतिपादयामि आनम्रनाक्यगणमञ्जुलमौलिमाला नीराज्यमानचरणद्वयविघ्नहन्तः कर्पूरदीपनिवहैस्तव पादपद्मं नीराजयामि ननु मां परिपाहि भक्तम् पुष्पाञ्जलिं प्रचुरयामि सुवर्णपुष्पैः सनमन्त्रपुष्पमपि च प्रतिपादयामि सर्वोपचारपनिवहाश्च समर्पयामि स्वामिन् गणाधिपसमुद्धर मां भवाब्धेः नारोग्यमद्य कलयेन च भोग्यजातं भाग्यं न वा विषयलं पटता निदानम् वैराग्यमेव सुतरामुपलम्भयन् मां स्वामिन् समुद्धर भवाम्बुनिधेर्दुरन्तात् इत्थं गणाधिपतिमानसपूजनं यः कैवल्यदं सुललितं पठतीह भक्त्या नागामि जन्म भयमस्ति हि तस्य पुंसः कैवल्यसौधमचिरादनुवीक्ष्यते सः वात्सल्यभाजनमगाधिपकन्यकाया मात्सर्यशून्यहृदयैर्भुवि भावनीयम् प्रत्योहजातविनिपातनलब्धवर्णा मत्योर्जितं हृदि भजामि गणाधिनाथम् आवाहयामि गणनाथमुमामहेश सर्वस्वभूतमपनीतदुरन्तरायम् योगीन्द्रमानससरोरुहंसविकास लीलाविशेषचतुरं निगमान्तनिष्ठम् माणिक्यमञ्जुलमरीचिमनोज्ञपार्श्वम् सान्द्रीभवन्मरकतावलिमेचकाभं मुक्तामणिप्रकरमे दुरितान्तरालं रत्नासनं तव हृदा परिकल्पयामि गङ्गादिपुण्यसरितां परिपूततीर्थैः पाद्यं तवाद्यवधिशून्यसमर्पयामि अर्घ्यं ददाम्यहमनर्घगुणाभिराम प्रत्योहवारणसुवारणवक्त्रतुभ्यं प्रत्याहृतैरखिलपुण्यसरिद्वराभ्यं तीर्थैर्ददाम्यमलमाचमनं च तुभ्यं सूक्तादिमन्त्रनिवहैरभिमन्त्रितैश्च पुण्योदकैस्तव शिरः स्नपयाम्यजस्रम् आचूडमाचरमणम्यभिषिच्य तीर्थैः आलोक्यन्नखिलमङ्गलमाननं ते
आनन्दनिर्भरमनाश्चुलुकीकृताक्षः किं वा भवामि सकलीकृतपुण्यजनमा कस्तूरिका घुमघुमीकृतचन्दनानि दिव्यं दुकूलयुगलं च ददामि तुभ्यं यज्ञोपवीतमभिमन्त्रितमर्पयामि दिव्यांश्च भूषणगणान् प्रतिपादयामि जातिसुचम्पकसरोरुहकुन्दमल्ली बिल्वादिभिर्बहुविधैरितरैश्च पुष्पैः त्वामरचयन्नमरसंहितसेव्यमानम् आराध्वजामि तु कदा कृतकृत्यभावम् स्वामिन् ददाम्यगरुगुग्गुलचन्दनादि धूपान् सुगन्धभरितान् शिवसूनवेते आजप्लुतामलसुवर्तिभिरेधमाना मा दर्शयामि ननु ते तपनीयदीपम् चोष्यैश्च भक्ष्यनिवहैश्च करम्बितं ते भोज्यं ददामि गणनायक दिव्यमन्त्रम् आमोदकं च गिरिजासुतमोदकानां स्वामिन् परश्यतमपि प्रतिपादयामि आनम्रनाक्यगणमञ्जुलमौलिमाला नीराज्यमानचरणद्वयविघ्नहन्तः कर्पूरदीपनिवहैस्तव पादपद्मम् नीराजयामि ननु मां परिपाहि भक्तम् पुष्पाञ्जलिं प्रचुरयामि सुवर्णपुष्पैः सनमन्त्रपुष्पमपि च प्रतिपादयामि सर्वोपचारपनिवहाश्च समर्पयामि स्वामिन् गणाधिपसमुद्धर मां भवाब्धेः नारोग्यमद्य कलयेन च भोग्यजातं भाग्यं न वा विषयलं पटता निदानम् वैराग्यमेव सुतरामुपलम्भयन् मां स्वामिन् समुद्धर भवाम्बुनिधेर्दुरन्तात् इत्थं गणाधिपतिमानसपूजनं यः कैवल्यदं सुललितं पठतीह भक्त्या नागामि जन्म भयमस्ति हि तस्य पुंसः कैवल्यसौधमचिरादनुवीक्ष्यते सः वात्सल्यभाजनमगाधिपकन्यकाया मात्सर्यशून्यहृदयैर्भुवि भावनीयम् प्रत्योहजातविनिपातनलब्धवर्णा मत्योर्जितं हृदि भजामि गणाधिनाथम् आवाहयामि गणनाथमुमामहेश सर्वस्वभूतमपनीतदुरन्तरायम् योगीन्द्रमानससरोरुहंसविकास लीलाविशेषचतुरं निगमान्तनिष्ठम् माणिक्यमञ्जुलमरीचिमनोज्ञपार्श्वम् सान्द्रीभवन्मरकतावलिमेचकाभं मुक्तामणिप्रकरमे दुरितान्तरालम् रत्नासनं तव हृदा परिकल्पयामि गङ्गादिपुण्यसरितां परिपूततीर्थैः पाद्यं तवाद्यवधिशून्यसमर्पयामि अर्घ्यं ददाम्यहमनर्घगुणाभिराम प्रत्योहवारणसुवारणवक्त्रतुभ्यं प्रत्याहृतैरखिलपुण्यसरिद्वराभ्यं तीर्थैर्ददाम्यमलमाचमनं च तुभ्यं सूक्तादिमन्त्रनिवहैरभिमन्त्रितैश्च
पुण्योदकैस्तव शिरः स्नपयाम्यजस्रम् आचूडमाचरमणम्यभिषिच्य तीर्थैः आलोक्यन्नखिलमङ्गलमाननं ते आनन्दनिर्भरमनाश्चुलुकीकृताक्षः किं वा भवामि सकलीकृतपुण्यजनमा कस्तूरिका घुमघुमीकृतचन्दनानि दिव्यं दुकूलयुगलं च ददामि तुभ्यं यज्ञोपवीतमभिमन्त्रितमर्पयामि दिव्यांश्च भूषणगणान् प्रतिपादयामि जातिसुचम्पकसरोरुहकुन्दमल्ली बिल्वादिभिर्बहुविधैरितरैश्च पुष्पैः त्वामरचयन्नमरसंहितसेव्यमानम् आराध्वजामि तु कदा कृतकृत्यभावम् स्वामिन् ददाम्यगरुगुग्गुलचन्दनादि धूपान् सुगन्धभरितान् शिवसूनवेते आजप्लुतामलसुवर्तिभिरेधमाना मा दर्शयामि ननु ते तपनीयदीपम् चोष्यैश्च भक्ष्यनिवहैश्च करम्बितं ते भोज्यं ददामि गणनायक दिव्यमन्त्रम् आमोदकं च गिरिजासुतमोदकानां स्वामिन् परश्यतमपि प्रतिपादयामि आनम्रनाक्यगणमञ्जुलमौलिमाला नीराज्यमानचरणद्वयविघ्नहन्तः कर्पूरदीपनिवहैस्तव पादपद्मम् नीराजयामि ननु मां परिपाहि भक्तम् पुष्पाञ्जलिं प्रचुरयामि सुवर्णपुष्पैः सनमन्त्रपुष्पमपि च प्रतिपादयामि सर्वोपचारपनिवहाश्च समर्पयामि स्वामिन् गणाधिपसमुद्धर मां भवाब्धेः नारोग्यमद्य कलयेन च भोग्यजातं भाग्यं न वा विषयलं पटता निदानम् वैराग्यमेव सुतरामुपलम्भयन् मां स्वामिन् समुद्धर भवाम्बुनिधेर्दुरन्तात् इत्थं गणाधिपतिमानसपूजनं यः कैवल्यदं सुललितं पठतेह भक्त्या नागामि जन्म भयमस्ति हि तस्य पुंसः कैवल्यसौधमचिरादनुवीक्ष्यते सः।